लोके वेदे च शब्दाः अभिन्नाः इति निरूपितम्। इदानीं शब्दानाम् एकत्वे सिद्धे अर्थः कः इति विचारः क्रियते। तत्र पूर्वपक्षी शब्दानां व्यक्तिवाचित्वं मन्यते। व्रीहि अवहन्ति, ब्राह्मणः न हन्तव्यः इत्यादि संख्यान्वय व्रीहि न वहन्ति, ब्राह्मणः न हन्तव्यः इत्यादि लिंगस्य संख्यायाः कारकस्य च जातौ अन्वयः न भवति। तथैव क्रियायाः जातौ अन्वयः न भवति। जातेः अमूर्तत्वात् तत्र क्रियान्वयः न भवति। अमूर्तत्वं नाम अक्रियत्वं। क्रियारहितायां जातौ क्रियायाः अन्वयः न भवति। जातेः लिंगान्वयः न भवति, कारकान्वयः न भवति। कारकान्वयो नाम करणत्वादीनाम् अन्वयः। तथैव संख्यान्वयः न भवति। जातेः एकत्वात् तत्र कपिञ्जलान् आलभेत इत्यादि मंत्रे बहुत्वान्वयः कपिञ्जलत्वजातौ न भवति। किञ्च गौः शुक्लः इति सामानाधिकरण्य निर्देशः अपि जातिवाचित्वे बाधकः। न हि गोत्वं शुक्लम् गौरेव हि शुक्ला भवति। एवञ्च व्यक्तिवाचित्वमेव स्वीकर्तव्यम्। तर्हि जातेः कथं बोधः इति प्रश्नः। जातेः आक्षेपात् बोधः। आक्षेपो नाम अर्थापत्तिः। अर्थापत्त्या जातेर्बोधः अथवा जातेः अनुमानात् बोधः। व्यक्तिं विना जातिः न भवति इति कृत्वा जातिं विना व्यक्तेः असत्वात् व्यक्तिशक्तिवादेऽपि जातेर्बोधः अर्थापत्त्या अनुमानाद् वा भवति। अत्र अनुमाने अर्थापत्तौ च दोषं वदन्ति नैयायिकाः। ततः अत्र लक्षणापक्षः एव खण्डदेवाचार्यैः सिद्धान्तीकृतः वर्तते। अथवा पक्षान्तरमपि उक्तमस्ति प्राचीनैः।
व्यक्तावेव शक्ति व्यक्तिशक्तिग्रहस्य कार्यतावच्छेदकम् जाति विशिष्ट व्यक्ति शब्दबोधत्वम् शक्तिर्हि व्यक्तिमात्रे गृह्यते अस्य शक्तिग्रहस्य स्वभावः जाति विशिष्ट व्यक्तिबोधजनकत्वम् इति एवञ्च लक्षणापि नापेक्षिता इत्यपि वदन्ति। अत्र कश्चित् प्रश्नः व्रीहीन् अवहन्ति इत्यत्र जातिरपि बोध्यते व्यक्तिरपि बोध्यते तत्र जाता शक्तिः इति सिद्धान्ती वदति व्यक्तौ शक्तिरिति भवन्तो वदन्ति तत्र विनिगमनाक बोध्यमानयोः जातिव्यक्त्योर्मध्ये व्यक्तावेव शक्तिः जातावेव शक्तिरित्यत्र किं प्रमाणम् इति चेत् लाघवमेव तत्र नियामकम् इत्युच्यते। जाते एकत्वात् एका शक्तिः स्वीक्रियते व्यक्तिशक्तिपक्षे व्यक्तीनाम् आनन्त्यात् शक्त्यानन्त्यम् स्वीकर्तव्यम् भवति इति दोषः। तत्र ज्ञानम् कारणम् इति कारणतात् वयम् नास्ति। शक्यत्वसम्बन्धेन घटपदवत्त्वज्ञानम् कारणम् तथा च अस्माकं मते न च विनिगमना विरहः व्यक्तौ शक्तिर्वा जातौ शक्तिर्वा इत्यत्र किं विनिगमकम् इति प्रश्नः। व्यक्तिशक्तिवादे लाघवम् अस्ति इति वदति। मया सिद्धान्तरीत्या उक्तमस्ति लाघवस्यैव नियामकत्वात् इत्यस्य अर्थः व्यक्तिशक्तिवादे लाघवम् नियामकम्। कथम् लाघवम् इति चेत् अत्र वदति तथा इत्यारभ्य शक्तिग्रहः स्वतन्त्रतया न कारणम् तत्र शक्यत्वसम्बन्धेन घटपदवत्ता ज्ञानम् कारणम् इति स्वीक्रियते। तथा च अस्माकं मते शक्यत्वसम्बन्धेन घटपदवान् घटत्वविशिष्टः इति ज्ञानम् कारणम् भवति। तत्र यत्र शक्यत्वसम्बन्धेन घटपदवत्ता ज्ञानम् विशेष्यता संबंधेन अस्ति तत्र विशेष्यता संबंधेन अथवा विषयता संबंधेन शब्दबोधो भवति इति कार्यकारणभावः। शक्यता संबंधेन घटपदवान् इति ज्ञानम् विशेष्यता संबंधेन घटे अस्ति तस्य ज्ञानस्य विशेष्यो भवति घटः। तस्मिन् घटे शब्दबोधः विषयता संबंधेन भवति इति कार्यकारणभावः भवति। भवतां मते घटत्वं शक्यत्वसम्बन्धेन घटपदवत् इति ज्ञानं कारणमिति वक्तव्यम्। अस्माकं मते शक्तिज्ञाने धर्मिता अवच्छेदकतया घटत्वस्य भानम्। भवतां पक्षे शक्तिज्ञाने धर्मी भवति घटत्वम् धर्मितावच्छेदकतया
घटत्वत्वं भाति इति कृत्वा गौरवम्। कथं गौरवम् इति चेत् घटत्वत्वं धर्मितावच्छेदकतया शक्तिज्ञाने भाति चेत् किं नाम घटत्वत्वम् इति प्रश्नः। घटत्वत्वं च घटेतर आवृत्तित्व विशिष्ट निखिल घटवृत्तित्व रूपम्। तत्र घटेतर आवृत्तित्व विशिष्ट निखिल घटवृत्तित्वम् इति यत् घटत्वत्वं वर्तते तत् निखिल घटपदार्थ घटितम् इति कृत्वा गौरवम् नाम सर्वेषां घटानां शक्तिग्रहे विषयत्वं तेन कार्यकारणभावे सर्वेषां घटानां भानं भवति चेत् गौरवं भवति उपस्थितिकृतम्। मम पक्षे तु शक्यत्वसम्बन्धेन घटपदविशिष्टः घटः इति शक्तिज्ञानं कारणम्। तत्र घटत्वमात्रं प्रविष्टमिति कृत्वा घटत्वस्य जातेः एकत्वात् एकस्य घटत्वस्यैव भानम् इति तत्र लाघवं भवति इति एतेषाम् आशयः। तत्र पृच्छति सिद्धान्ती व्यक्तौ शक्तिः स्वीक्रियते चेत् प्रत्येकं व्यक्तौ शक्तिः स्वीकर्तव्या भवति। व्यक्तीनाम् आनन्त्यात् शक्त्यानन्त्यं भविष्यति इति तत्रोच्यते फलमुखत्वात् नायं दोषः इति। तत्र कथं फलमुखत्वम् इति चेत् घटपतवान् घटः इति शक्तिग्रहात् शाब्दबोधः भवति। शाब्दबोधरूपफलम् अन्यथा न सिद्ध्यति इति कृत्वा इदं गौरवं फलमुखं भवति। फलमुखम् इत्यस्य फलानन्तरम् इदं गौरवज्ञानं भवति। अतः कार्यकारणभावात् सिद्धात् फलं भवति। अनन्तरं जायमानं गौरवज्ञानं प्रतिबन्धकं न भवति इति अर्थः प्रकृते नास्ति। प्रकृते फलमुखत्वं नाम फलं शाब्दबोधः। शाब्दबोधस्य फलस्य जायमानत्वात् एतादृश गौरवं दोषाय न भवति इति वदति। एवञ्च धर्मितावच्छेदककोटौ अनन्तव्यक्तीनां प्रवेशाभावकृतलाघवात् व्यक्तावेव जातिः अथवा जातिविशिष्ट व्यक्तावेव शक्तिः जातिविशिष्टव्यक्तौ वा शक्तिर्भवतु जातावेव शक्तिरिति पक्षः मास्तु इत्युच्यते।
जाति विशिष्ट व्यक्तौ शक्तिपक्षस्तु व्यक्तिशक्ति पक्षापेक्षया लघुभूतः व्यक्तीनाम् अनन्तत्वात् एकैक व्यक्तौ शक्ति कल्पनापेक्षया जाति विशिष्ट व्यक्तावेव शक्ति कल्पनीया इत्युच्यते। तदानीं जात्या उपलक्षितासु सर्वासु व्यक्तिषु एका शक्ति इत्यर्थः। जातेः उपलक्षणत्वेऽपि सर्वासु व्यक्तिषु एका शक्ति न भवति इत्युक्तौ तत्र वक्तव्यम् योऽयं शुक्लवासाः स देवदत्तः इत्युच्यते। शुक्लवासस्त्वम् उपलक्षणीकृत्य देवदत्तस्य बोधो भवति। देवदत्ते शक्तिः कथं गृह्यते इति चेत् शुक्लवासत्वेन उपलक्षणेन गृह्यते इति वदामः। तथापि शुक्लवासस्त्वं शक्तिग्रहे न भासते इति व्यक्तिमात्र शक्तिवादिनः जाति विशिष्ट शक्तिवादिनस्तु जातेः उपलक्षणत्वपक्षे बोधः न भवति इति मन्वानाः जाति विशिष्ट व्यक्तौ शक्तिं स्वीकुर्वन्ति। परन्तु पक्षद्वयेऽपि शक्त्यानन्त्यं स्वीकर्तव्यमेवेति पूर्वपक्षिणाम् अभिप्रायः। यतः नैयायिकादिभिः स्वीकृता सामान्य लक्षणा प्रत्यासक्तिः एतैः न स्वीकृता। सामान्य लक्षणा प्रत्यासक्तिं विना जाति विशिष्ट व्यक्ति पक्षे शक्त्यानन्त्यवारणं नवीन नैयायिकैः उक्तम् अपि एतैः न स्वीकृतम्। अतः अत्र ग्रन्थे पूर्वपक्षतया स्थापितपक्षे शक्त्यानन्त्यम् इष्टमेव। अत्र सिद्धान्तः घटः शक्यत्वसम्बन्धेन घटपदवान् इति शक्तिग्रहः कारणम् इत्युच्यते। यदुक्तं भवता स्वातन्त्र्येण शक्तिज्ञानस्य न कारणत्वम् शक्तेः सम्बन्धविधयैव भानम् पदवान् अर्थः इत्येव शक्तिज्ञानम्। शक्तेः सम्बन्धविधयाभावेन तस्याः तत्त्वेन ज्ञानरूपम् स्वातन्त्र्येण ज्ञानं नापेक्ष्यते इति। तत् स्वीक्रियते चेदपि भवतां पक्षे गौरवं भवति। घटः शक्यत्वसम्बन्धेन घटपद वान् इति
शक्तिग्रहे घटत्वं धर्मितावच्छेदकं भवति। तत्र पृच्छामः घटपदं शक्तत्वसम्बन्धेन घटवत् इति शक्तिग्रहः कुतः कारणत्वेन नावलम्ब्यते? विनिगमनाविरहात् एवं भवतु। अनन्तरं अनन्तकार्यकारणभावः भवतां पक्षे प्रसज्जति। व्यक्तिभेदेन कार्यकारणभावाः अनन्ताः भवन्ति भवतां पक्षे। अस्माकं पक्षे तु घटपदं घटत्ववत् इति शक्तिग्रहः स्वीक्रियते। तत्र घटस्य विशेष्यत्वे घटव्यक्तिभेदेन शक्तिग्रहाः भिद्यन्ते। अनंत शक्तिग्रहः अपेक्षितः। अस्माकं पक्षे शक्तत्वसम्बन्धेन घटत्ववत् घटपदम् इति शक्तिग्रहः एव स्वीक्रियते। तत्र प्रश्नः घटत्वं शक्यत्वसम्बन्धेन घटपदवत् इति शक्तिग्रहः कुतः भवता न स्वीक्रियते? विनिगमनाविरहात् तदपि स्वीक्रियताम्। विनिगमनाविरहात् तथापि स्वीक्रियताम् इति प्रश्नः। तत्रोच्यते घटत्वं शक्यत्वसम्बन्धेन घटपदवत् इति शक्तिग्रहः स्वीक्रियते चेत् धर्मितावच्छेदकतया घटत्वस्य प्रवेशः भवति। अतः गौरवं भवति। घटपदं शक्तत्वसम्बन्धेन घटत्ववत् इति शक्तिग्रहः यदि स्वीक्रियते तदानीं घटत्वं विशेषणतया भाति। तत्र घटत्वस्य प्रवेशः नास्ति इति विनिगमना तत्र वर्तते। घटत्वं जातिः, जातेः स्वरूपेणैव प्रकारता संभवति। जातेः स्वरूपेण विशेष्यत्वं तु न स्वीक्रियते। अतः घटत्वस्य प्रवेशः नास्ति। तत्र प्रश्नः प्रकृते घटत्वजातिः समवायसम्बन्धेन न भाति। शक्तत्वसम्बन्धेन घटपदे प्रकारतया भाति। जातेः समवायातिरिक्तसम्बन्धेन स्वरूपेण भानं नास्ति किल इति चेत् तत्र वदति जातेः समवायसम्बन्धेनैव स्वरूपेण भानम्, अन्येन सम्बन्धेन स्वरूपेण भानं नास्ति इत्यत्र प्रमाणं नास्ति। नैयायिकादिभिरपि जातेः समवायातिरिक्तेन सम्बन्धेन स्वरूपतः भानं स्वीकृतम्। घटमहं जानामि इति अनुव्यवसाये घटत्वं समवायातिरिक्तसम्बन्धेन स्वरूपतः भाति इति स्वीक्रियते। घटत्व प्रकारक घटविशेषक ज्ञानवान् इति तत्र विषयः। तत्र घटत्वस्य प्रकारितायां निरूपितत्वसम्बन्धेन स्वरूपतः भानं स्वीक्रियते।
कैश्चित् प्रकारिता संबंधेन घटत्वं ज्ञाने स्वरूपतः भासते तत्र इति वदन् इति स्वीकृतम्। अथवा अन्यदपि स्थलं खण्डदेवाचार्येण कौस्तुभे प्रदर्शितम्। अनुभवत्व अन्य इति लक्षणम् अनिमितेः दीधितो वर्तते। तस्य लक्षणस्य व्याख्याने जगदीशतर्कालङ्कारैः जातेः स्वरूपतः समवायातिरिक्तेन अन्येन सम्बन्धेन भानं स्वीकृतम् इति। एवञ्च अस्माकं मते शक्त्यान्त्यदोषोऽपि नास्ति इति लाघवम्। किञ्च नागृहीतविशेषणा बुद्धिः विशिष्टेषु उपजायते इति न्यायेन प्रथमतः विशेषणस्य उपस्थितिः अनन्तरमेव विशिष्टज्ञानम् इति रीतिः वर्तते इति। विशेषणे घटत्वादौ एव शक्तिः स्वीकर्तव्या। घटत्वविशिष्ट व्यक्तौ शक्तिः स्वीक्रियते चेत् पदस्य विरम्य व्यापारापत्तिः दोषः भवति। विरम्य व्यापारापत्तिर्नाम पदं प्रथमतः घटत्वं बोधयति, घटत्वम् उपस्थापयति इति वा भवतु। मीमांसकमते उपस्थानापेक्षया अतिरिक्तम् अभिधानं स्वीक्रियते। प्रथमतः घटत्वाभिधानम्, अनन्तरं घटत्वविशिष्टं व्यक्त्यभिधानम् इत्युक्तौ शब्दस्य कार्यद्वयं भवति इति दोषः। अतः प्रथमोपस्थितायां जातावेव शक्तिः स्वीकार्या इति स्थितिः। एवम् अरुणया पिङ्गाक्ष्या क्रीणाति इत्यत्र अरुणादिशब्देष्वपि आरुण्यगुणे शक्तिः। गुणस्तावत् आरुण्यरूपः सकल पदार्थेषु वर्तमानः एकः इति प्राचीनमीमांसकसिद्धान्तः। नवीनास्तु व्यक्तिभेदेन आरुण्यं भिन्नमेव, आरुण्यत्वे शक्तिः इति वदन्ति। तत्र द्रव्यपर्यन्तवाचित्वं न स्वीकर्तव्यम् इति स्थितिः। तर्हि प्रश्नः, जातावेव शक्तिः यदि स्वीक्रियते तर्हि व्यक्तेर्बोधः कथं भवति इति। पूर्वपक्षिणा व्यक्तौ शक्तिः जातौ लक्षणा इति व्यक्तौ शक्तिः जातौ लक्षणा इति पूर्वपक्षिणां मतम्। इदानीं सिद्धान्तः एवं भवति। कथं व्यक्तेर्बोधः इति पृष्टे जातिव्यक्त्योः भेदाभेदः स्वीक्रियते कैश्चित्, तत्र भेद इव अभेदोऽपि वर्तते। एवञ्च जातिविषयकशक्तिग्रहस्य व्यक्तिबोधकत्वं संभवति एकः पक्षः। अथवा जातिशक्तिग्रहः एव कारणं
तस्य कार्यतावच्छेदकम् जाति विशिष्ट व्यक्ति बोधत्वम् इति स्वीक्रियते इति। इदं पक्षद्वयम् अपि कौस्तुभे निरूपितं वर्तते। तत्र भेदाभेदपक्षः प्राचीन मीमांसकसम्मतः वर्तते। सिद्धान्तस्तु जाति विषयक शक्तिग्रहस्य जाति विषयक शाब्दबोधत्वं कारितावच्छेदकम्, गुण विषयक शक्तिग्रहस्य गुण विषयक शाब्दबोधत्वमेव कारितावच्छेदकम्। व्यक्तिः कथं बोध्यते इति चेत् तृतीयान्तस्थले व्यक्तिः पदात् न भासते। दध्ना जुहोति इत्यस्ति। दधिपदस्य दधित्वे शक्तिग्रहः। तृतीया विभक्तेः करणत्वमर्थः। दधित्वविष्ठम् करणत्वम् पदात् बोध्यते। दधित्वस्य दधिद्वारा करणत्वम् संभवति। द्रव्य परिच्छेद द्वारा जाते गुणस्य च करणत्वम् इति यावत्। एवं दध्ना जुहोति इत्यत्र नपुंसकलिङ्गम् विभक्तेरर्थः, एकत्व संख्या अपि विभक्तेरर्थः। तयोः लिंगसंख्ययोः कथं जातौ अन्वयः इति चेत् पार्ष्ठिकः जातिगुणसम्बन्धः इति। नाम प्रथमतः अयम् आशयः लिंगम् संख्या च समानपदोपात्तत्वप्रत्यासत्या सामानाधिकरण्येन कारणत्वे एव अन्वितः, परन्तु द्रव्ये लिंगस्य संख्यायाश्च अन्वयः पार्ष्ठिकः इति पंक्तेः अर्थः। लिंगसंख्ययोरपि सामानाधिकरण्येन जातिगुणसम्बन्धः भवति। अस्य पंक्तेः किञ्चित् सावधानम् अर्थवर्णनं कर्तव्यम्। इयं पंक्तिः लिंगसंख्ययोरपि भाषाधिकरणन्यायेन सामानाधिकरण्येन पार्ष्ठिकः जातिगुणसम्बन्धः इत्यस्ति। जातिगुणयोः एव द्रव्यपरिच्छेदद्वारा कारणत्व उपपत्तेः इति पूर्वपंक्तिः। जातेः गुणस्य च द्रव्यपरिच्छेदद्वारा कारणत्वं संभवति।
लिंगसंख्ययोः कथं कारणत्वम् इति प्रश्नः। दध्ना जुहोति इत्यस्ति। दध्ना जुहोति इत्यत्र दधित्व जाते द्रव्य परिच्छेद द्वारा कारणत्वम्। लिंग संख्ययोः तत्र भासमानयोः कथं कारणत्वं संभवति। यतः लिंगं संख्या च विभक्त्यर्थः, विभक्तेरेव कारणत्वमपि अर्थः। समानपदोपात्तत्व प्रत्यासत्य लिंग संख्ययोः कारणत्वे एव अन्वयः वक्तव्यः। तर्हि प्रश्नः भवति लिंग संख्ययोः कथं कारणत्वं भवितुमर्हति, द्रव्यं हि कारणं भवति इति। तत्र उच्यते सामानाधिकरण्येन जातिगुणसम्बन्धः स्वीक्रियते इति। लिंग संख्ययोः साक्षात् कारणत्वं नास्ति। लिंग संख्ययोः सामानाधिकरण्य संबंधेन जातौ अन्वयः दध्ना जुहोति इत्यत्र। एवञ्च कारणत्वं संभवति। अत्र प्रश्नः कारणत्वं लिंगस्य संख्यायाश्च किमर्थं वक्तव्यम्। प्रातिपदिकार्थस्य दधित्वस्य हि कारणत्वम् उक्तमस्ति, तदेव समर्थनीयम् इति चेत् समानपदोपात्तत्वप्रत्यासत्य कारणत्वं लिंगसंख्ययोः भाति, तत् निरूपणीयं चेत् समानाधिकरण्यप्रत्यासत्य निरूपणीयम् इत्यर्थः। अस्तु, सामानाधिकरण्यप्रत्यासत्य निरूपणीयं चेत् लिंगं संख्या च प्रातिपदिकार्थे वर्तते, तत्र कारणत्वम् अस्ति इति सामानाधिकरण्यम् इति आशयः। जातिगुणयोः सम्बन्धस्तावत् पाष्ठिकः भवति इति आशयः। लिंगसंख्ययोः द्रव्यघटित सामानाधिकरण्य संबंधेन कारणत्वे अन्वयः प्रथमतः। जातिगुण संबंधस्तावत् लिंगसंख्ययोः पाष्ठिकः, नाम शाब्दबोध अनन्तरं मानसबोधे जातिगुणयोः लिंगं संख्या च अन्वेति, नाम जातिः लिंग समानाधिकरणा, गुणः लिंग समानाधिकरणः इति बोधः पश्चात् मानस रूपः जायते इति आशयः। पंक्त्यन्वयः एवं भवति। लिंग संख्ययोरपि सामानाधिकरण्ये लिंग संख्ययोरपि सामानाधिकरण्येन कारणत्व उपपत्तेः पाशाधिकरण न्यायेन सामानाधिकरण्येन कारणत्व उपपत्तेः पाष्ठिकः जातिगुण संबंधः इति पंक्त्यर्थः। अत्र प्रश्नः क्रियते, पाशाधिकरण न्यायः कुतः आगतः इति। तत्र व्यक्तिपरिच्छेदकतया प्रतीयमानं लिंगं तथा प्रतीयमाना संख्या
तयोः व्यक्तावेव अन्वयः वक्तव्यः। व्यक्तेः किल परिच्छेदः लिंगेन क्रियते संख्यया क्रियते तर्हि व्यक्तिपरिच्छेदः कर्तव्यश्चेत् व्यक्तौ लक्षणा कर्तव्यः इति प्रश्नः। व्यक्तौ लक्षणा कर्तव्या इति शंका। तत्र उक्तं पाशाधिकरणन्यायेन इति। पाशान् प्रोमोक्तु इति मंत्रः। प्रकृतौ बहुपाशकत्वं नास्ति। किं कर्तव्यम् इति चेत् प्रातिपदिकं मुख्यं भवति। संख्या तु गुणभूता। एवञ्च संख्यायां तावत् गौणरीतिः आश्रयितुं शक्यते। बहुत्वस्य अविवक्षा भवतु। अविवक्षायां सत्यां प्रकृतावेव अयं मन्त्रः अन्वेति। प्रकृतिप्रत्ययोर्मध्ये प्रत्ययः मुख्यः कारकविषये। संख्याविषये तु तथा नास्ति। सत्त्वप्रधानानि नामानि इति निरुक्तवशात् प्रकृत्यर्थापेक्षया कारकं मुख्यम्। लिंगसंख्यापेक्षया प्रातिपदिकार्थो मुख्यः। अतः तत्र गुणे तु अन्याय्य कल्पना इति न्यायेन तत्र बहुत्वस्य अविवक्षा कृता। तथा प्रकृतेऽपि वक्तव्यम्। कथम् उच्यते इति चेत् कस्मिन् अंशे दृष्टान्तः इति चेत् भवता प्रातिपदिकस्य व्यक्तौ लक्षणा कर्तव्या इति शङ्कितम्। तत्र सिद्धान्ती वदति प्रातिपदिके लक्षणा न कर्तव्या। लिंगसंख्यान्वयानुरोधेन प्रातिपदिके लक्षणा मास्तु। लिंगम संख्या च गुणभूते तयोः प्रातिपदिकार्थे पाष्ठिक अन्वयः भवतु साक्षात्। इति तदनुरोधेन लक्षणा न कर्तव्या। तत्र यथा वा विकृतौ अस्य मंत्रस्य उत्कर्षः नोक्तः। नाम यत्र बहुपशुकत्वम् अस्ति तत्र अयं मन्त्रः तत्र नेतव्यः इति पूर्वपक्षः। बहुत्वस्य तावत् अविवक्षा न कर्तव्या। पाशमन्त्रः यत्र संगच्छते तत्र नेतव्यः इति पूर्वपक्षः। तत्र उक्तम् गुणे तु अन्यायकल्पना क्रियते। मुख्यभूत पाशप्रातिपदिकस्य उत्कर्षः मास्तु। पाश प्रातिपदिकस्य अन्यत्र उत्कर्षो वा बहुत्वस्य अविवक्षा वा इति चेत् मुख्यानुग्रहः न्याय्यः इति रीत्या पाशमन्त्रस्य अन्यत्र उत्कर्षः न कर्तव्यः इति यथा उक्तं तद्वत् अत्र प्रातिपदिके लक्षणा न कर्तव्या इत्युक्तम्। आचार्य अत्र पाष्टिकबोधः इत्युक्ते मानसबोधः। पाष्टिकबोधे
तत्र विरम्यव्यापारः न भवति वा? पाष्ठिकबोधः शाब्दबोधो नास्ति। शाब्दबोधश्चेत् विरम्यव्यापारः, शब्दस्तु शाब्दबोधं जनयित्वा विरमति। मानसबोधस्तु स्वकारणेन भवति, अतः विरम्यव्यापारदोषः न भवति। एवञ्च अस्याः पङ्क्तेः अर्थः एवं भवति, लिङ्गसङ्ख्ययोरपि पाशाधिकरणन्यायेन सामानाधिकरण्येन करणत्व उपपत्तेः। सामानाधिकरण्येन करणत्वं लिङ्गसङ्ख्ययोरपि सम्भवति इति कृत्वा पाष्ठिकः जातिगुणसम्बन्धः इति पङ्क्त्यर्थः। सामानाधिकरण्येन इत्यत्र द्रव्यघटितसामानाधिकरण्यम् अर्थः। पाष्ठिकः जातिगुणसम्बन्धः अपि सामानाधिकरण्यरूपः एव। तत्र पाष्ठिकः द्वित्वबहुत्वान्वयः यत्र बाधितः वर्तते, साक्षात् बाधितः वर्तते, तत्र व्यक्ति लक्षणा कर्तव्या इति वदति। अत्र अयम् आशयः सामानाधिकरण्येन करणत्व उपपत्तेः इत्यस्ति। अनन्तरं पाष्ठिकः जातिगुणसम्बन्धः इत्यस्ति। तत्र सामानाधिकरण्येन इति नान्वेति। तत्र सामानाधिकरण्येन सम्बन्धेन इति नान्वेति। तत्र व्याख्याता पृच्छति, यत्र द्वित्व बहुत्वान्वयः जातो बाधितः वर्तते, तत्र लक्षितं व्यक्त्यैव अन्वयः वक्तव्यः लिङ्गसङ्ख्ययोः इति कश्चित् अंशः उच्यते। व्याख्यात्रा प्रकृते तु एकवचनान्ते जातिगुणाभ्यां साक्षात् सम्बन्धः पाष्ठिकः स्वीक्रियते इति वदति। द्वितीयान्तादिपदस्थले तु जातिगुणयोः लक्षणया व्यक्तिबोधकत्वं स्वीक्रियते। कथमिति चेत् व्रीहिः नावहन्ति इत्यस्ति। तत्र व्रीहिपदस्य व्रीहित्वमर्थः लक्षणया व्रीहित्वेन व्रीहिव्यक्तिः गृह्यते, तत्र बहुत्वान्वयः स्वीक्रियते। क्रियाजन्यफलशालित्वं कर्मत्वं, क्रियाजन्यफलशालित्वरूपकर्मत्वं तावत् सामानाधिकरण्यसम्बन्धेन जातौ वक्तुं न शक्यते। फलं सामानाधिकरण्यसम्बन्धेन जातौ अस्ति इति कथनमयुक्तम्। कुतः? वृत्तिनियामकसम्बन्धेन क्रियाजन्यफलवत्वरूपकर्मत्वं वक्तुं न शक्यते इति कृत्वा तत्र व्यक्तिलक्षणा स्वीकृता, तृतीया स्थले तु व्यक्तिलक्षणा न स्वीकृता इति विशेषः। लिङ्गसङ्ख्याद्यन्वयश्च साक्षात् सम्बन्धेनैव व्यक्तौ अथवा तत्रापि विचारः कर्तुं शक्यते, परन्तु अनेन निर्णयः कृतः द्वितीयास्थले साक्षात् सम्बन्धेनैव व्यक्तौ लिङ्गसङ्ख्ययोरन्वयः। सामानाधिकरण्यञ्च
व्यक्तिद्वारकम् इति। अयम् आशयः लिङ्गसङ्ख्ययोश्च साक्षात् सम्बन्धेन अन्वयः इति एकः पक्षः, अथवा लिङ्गसङ्ख्ययोश्च समानाभिधानश्रुत्या सामानाधिकरण्यसम्बन्धेन कर्मत्वाद्यन्वयः भवतु इति वदति। अत्र मूले वाकारः नास्ति। लिङ्गसङ्ख्याद्यन्वयश्च साक्षात् सम्बन्धेनैव सामानाधिकरण्यञ्च व्यक्तिद्वारकमिति सर्वं सुस्थम् इत्यस्ति। तत्र लक्षणा स्वीक्रियते, अस्याः पङ्क्तेः एव अर्थः। लक्षणा स्वीक्रियते चेत् साक्षात् सम्बन्धेनैव अन्वयः, सामानाधिकरण्येन अन्वयस्तु तृतीयादिस्थले उक्तम्। तत्र तावत् सामानाधिकरण्यं व्यक्तिद्वारकम् इत्यर्थः। एवञ्च वाकाराभावेऽपि नक्षतिः, अथवा अत्र पक्षद्वयम् उक्तम् इत्येव भाति। लिङ्गसङ्ख्यान्वयश्च साक्षात् सम्बन्धेन भवति इति एकः पक्षः, सामानाधिकरण्ये पक्षः अपि अनेन स्वीक्रियते इत्येव व्याख्यान अनुरोधेन भाति। अत्र प्रथमतः जातिः बोध्यते, अनन्तरं लक्षणया व्यक्तिः बोध्यते चेत् विरम्य व्यापारापत्तिः इति कश्चित् दोषः परैः क्रियते लक्षणापक्षे। तत्र समाधानम् एवं भवति, यत्र प्रथमतः जातेः बोधः स्वीक्रियते अनन्तरं व्यक्तेर्बोधः स्वीक्रियते तत्रैव विरम्य व्यापारापत्तिदोषः भवति। अस्माकं तु एक एव शाब्दबोधः भवति, युगपदेव जातिविशिष्टव्यक्तेः बोधो भवति। जातो शक्तिग्रहात् जातेः उपस्थितिः, अनन्तरं लक्षणया व्यक्तेरुपस्थितिः, बोधस्तु सकृदेव भवति इति कृत्वा विरम्य व्यापारापत्तिदोषः न भवति। युगवत् वृत्तिद्वय विरोधोऽपि नास्ति। यथा वा गङ्गापथस्य प्रवाह उपस्थिति अनन्तरं तीरे लक्षण ज्ञानाधीन उपस्थितिर्भवति चेदपि युगपद् वृत्तिद्वय विरोधरूप दोषः नास्ति। तद्वत् नाम शक्यार्थस्य जातेः पदार्थान्तर अन्वयात् प्रागेव लक्ष्यार्थस्य प्रतीतिर्भवति। नाम शाब्दबोधः युगपदेव भवति, शक्यार्थस्य लक्ष्यार्थस्य च इति स्थितिः। अत्र पूर्वपक्षे प्रयोजनम् उच्यते। पूर्वपक्षी व्यक्तिवाचित्वं स्वीकरोति, रथन्तरम् उत्तरयोः गायति इति एकं वाक्यं वर्तते। उत्तरा नाम ग्रन्थविशेषः। उत्तरा ग्रन्थस्थयोः तत्र ऋचोः रथन्तरं गायति, ऋचि अध्यूढं सामगीयते, ऋचि सामगानं क्रियते, योनि ऋचि रथन्तर सामगीयते। इदमेव साम उत्तरयोः ऋचोः अपि
नीयते अतिदिश्यते तत्र रथंतर शब्दः पूर्वपक्षी मते रथंतर सामाधिकरण भूत ऋग्वाची जातिवाचक शब्दस्य व्यक्तिवाचकत्वं पूर्वपक्षी मन्यते सामवाचक शब्दस्य सामाश्रय ऋग्वाचकत्वं सः वदेत् तर्हि उत्तरयोर्गायति इत्यत्र उत्तरापदलक्षितम् उत्तराकार्ये योनिः विधीयते योनिर्नाम योनिऋक् इदम् योनिऋग्रूपम् वस्तु रथंतर शब्दार्थ उत्तरा कार्ये योनिऋग् विधीयते यतः रथंतरस्य ऋग्रूपस्य ऋगंतरे विधानं न भवति अतः उत्तरापदलक्षिते उत्तराकार्ये उत्तराऋक् कार्ये इयं ऋक् विधीयते पूर्वपक्षे सिद्धान्ते तावत् रथंतर शब्दः साममात्र वाचकः गीतेः अधिदेशः साम्नः योनिरिचि उत्पन्नस्य साम्नः उत्तरयोः ऋचोः अधिदेशः इति अर्थः भवति